भक्ति योगः अर्जुन उवाच एवं सततयुक्ता ये भक्तास्तं पर्युपासते ये चापि अक्षरम् अव्यक्तं तेषां के योगवित्तमा। श्री भगवान उवाच मय्यावेशमनो ये मां नित्ययुक्ता उपासते श्रद्धया परयो उपेता ते मे युक्ततमा मतः। ये तु अक्षरम् अनिर्देशम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थम् अचलं ध्रुवम् संयमेन्द्रियग्रामम् सर्वत्र समबुद्धय ते प्राप्नुवन्ति मामेव सर्वभूतहिते रतः। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखम् देहवद्भिरवाप्यते। ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्परः अनन्यनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्यु संसारसागरात् भवामि न चिरात् पार्थ मय्या वेशितचेतसाम् मय्येव मनो आत्मस्थं मयि बुद्धि निवेशय निवसिष्यसि मज्जेव अत ऊर्ध्वं न संशयः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अभ्यासेऽपि असमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिं मवाप्स्यसि अथैतदप्य शक्तोऽसि कर्तुं मज्योगमाश्रितः सर्वकर्म फलत्यागं ततः कुरु यतात्मवान् श्रेयो हि ज्ञानं अभ्यासात् ज्ञानं ध्यानं विशिष्यते ध्यानात् कर्म फलत्याग त्यागात् शान्ति अनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्मम निरहंकार समदुःख सुखक्षमे संतुष्ट सततं योगी जतात्मा दृढ़ निश्चयः
मज्जर्पुयित